नमोऽस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसम्भवात्मने सहस्रयोगोद्भवभावभागिने सहस्रसङ्ख्यायुधधारिणे नमः। यन्मण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखं क्षयकारणं च पुनातु मां तस्य वितुर्वरेण्यं। यन्मण्डलं देवगणैः सुपूजितं विप्रैस्तुवं भावनमुक्तिकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तस्य वितुर्वरेण्यं। यन्मण्डलं ज्ञानघनं त्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजोमय दिव्यरूपं पुनातु मां तस्य वितुर्वरेण्यं। यन्मण्डलं गूढमतिप्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत्सर्वपापक्षयकारणं च पुनातु मां तस्य वितुर्वरेण्यं। यन्मण्डलं व्याधिविनाशदक्षं यद्युग्रजुःसुमासु सम्प्रगीतं प्रकाशितं येन च भूर्भुवस्व पुनातु मां तस्य वितुर्वरेण्यं। यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्गाः यद्योगिनो योगजुषाञ्च सङ्घा पुनातु मां तस्य वितुर्वरेण्यं। यन्मण्डलं सर्वजनैश्च पूजितं ज्योतिश्च कुर्यादिहमर्त्यलोके यत्कालकालाद्यमनादिरूपं पुनातु मां तस्य वितुर्वरेण्यं। यन्मण्डलं विष्णुश्चतुर्मुखाख्यं यदक्षरं पापहरं जनानां यत्कालकल्पक्षयकारणं च पुनातु मां तस्य वितुर्वरेण्यं। यन्मण्डलं विश्वसृजं प्रसिद्धं उत्पत्तिरक्षं प्रलयप्रगल्भं यस्मिन् जगत्संहरतेऽखिलं च पुनातु मां तस्य वितुर्वरेण्यं। यन्मण्डलं सर्वगतस्य विष्णोः आत्मा परन्धाम विशुद्धतत्त्वं सूक्ष्मान्तरैर्योगपथानुगम्यं पुनातु मां तस्य वितुर्वरेण्यं। यन्मण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां तस्य वितुर्वरेण्यं। सूर्यमण्डलस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते इति श्री भविष्योत्तरपुराणे श्रीकृष्णार्जुनसंवादे सूर्यमण्डलस्तोत्रम्। हरि ओम्।